अग्रिमः क्षणस्य जी क्षणानां क्षणान्तरं न स्थितिः। भवति, अवस्था न भवति। यदा वस्तु नश्वरं तदा उत्पत्तिक्षण एव नश्यत् अनवस्थायां तस्य विनाशं प्राप्नोतो वस्तुनः जी सर्वकार्यं जी प्रकाशकत्वादिकं न युज्यते, न संगतिमावहति। यदि च तदवस्तु जी दीपादिकं घटादिकं वा स्वकार्यं प्रकाशादिकं ज्ञानादिकं वा कृत्वा विनश्येत तदा क्षणान्तरम् अवस्थितिरिति भवदभिमतक्षणभङ्गवादभङ्गः। येषां क्षणभङ्गवादे एव अत्र भङ्गः जायते। दूषणानन्तरं माह कुर्वद्वेति अथवा यदि तद्वस्तु एतावता ये मतान्तराणां निरसनस्य मुख्यं प्रयोजनं इदम् अस्ति यत् केनापि कस्यापि रीत्या शिवस्य परमेश्वरस्य आत्मना वा सर्वात्मकत्वं न सिद्ध्यति। अतएव येन येन यस्मिन् यस्मिन् मते परमेश्वरस्य सर्वात्मभावं न सिद्ध्यति तं मतमेव निरस्य स्वकीयं मतं स्थापनीयं भवति। अतएव यत् असकृत्यैव मतान्तराणां खण्डनं भवति तस्य औचित्यम् एतदेव। ये क्षणगणः दूषणान्तरं माह अथवा यदि तदवस्तु अकार्यत्वं ज्ञानप्रकाशादिकं कुर्वत् सम्पादयत् नश्यति इति भवता कथ्यते तदा तस्य वस्तुनो नश्वररूपदा क्षणभङ्गिमा कुतः नैव स्यात्। यदि भवता यत् प्रोक्तं स्वकार्यं प्रकाशनादिकं कृत्वा तत् नश्यति दीपप्रकाश दीपस्य दीपशिखादिवत् दीपशिखायाः दीपशिखायामपि एभ्यः क्षणिकत्वं मन्यते। प्रतिक्षणं दीपशिखायाः येषां विस्फुलिङ्गानां सङ्घातो हि नाम दीपशिखा वर्तते। तो तस्मिन् दीपशिखायां विस्फुलिङ्गाः उत्पद्यन्ते नश्यन्ति च तत् स्वकार्यं सम्पाद्य नश्यन्ते। तो तत्र क्षणभङ्गिमा कुतः, अर्थात् तत् क्षणभङ्गिमा एव न सिद्ध्यति दीपशिखादौ। कुर्वद्वा चार्थकार्यत्वं कुतो नश्वररूपता कारणान्तरजन्यत्वे कारणान्तरसङ्गता। यदि कारणान्तरं जन्यते तो तस्य कारणान्तर संगता भविष्यति। तो संगता यदि संगतिः तर्हि नश्वरत्वं नास्ति। भावस्य भावजनने युक्तत्वं न क्षणस्थितेः न घटात् घटसम्भूतिः समवायात्यवेक्ष्यता। यतोहि भवन्मते यदि पदार्थ क्षणस्थायिनः और घटेन घटस्य उत्पत्तिर्न भवति, यतोहि घटरूपकार्यस्य उत्पत्तौ समवायी कारणानाम् अपेक्षा भवति। घटस्य उत्पत्तौ समवायी कारणानां यदपेक्षा वर्तते समवायी कारणं तो कारणं नङ्क्ष्यति नङ्क्ष्यति न वा। यदि कारणं नङ्क्ष्यति तो तर्हि ते घटादीन् निर्मातुं न शक्ष्यन्ते। यदि न नश्यन्ते तो तर्हि घटस्वरूप एव। अतएव कार्यान्तरं न घटेन घटस्य उत्पत्तिः घटेन कार्येण कार्यस्य उत्पत्तिर्न न उपपन्नम्। अतएव नष्टस्य कर्तृत्वं मनष्टस्य स्वरूपिता तत्सत्ता साक्षी साक्षता क्षणिकत्वेपि सत्वम् अपि अक्षगोचरम्। सादृश्यात् भ्रान्तमक्ष्यं चेत् अदुष्टं प्राग्रहे यथा दृष्टान्ते हि सादृश्ये प्रत्यक्षेण क्षणग्रह दीपज्वाला समूहेषु कंपनम न विनाशिता। संहितां मते ये नद्याः धारावाहिकता और दीपशिखाया दीपज्वाला समूह क्रमेण नश्यन्ति इति यत् येषां मतमस्ति उदाहरणत्वेन द्वे उदाहरणे दीयते तदपि विसङ्गतम्। नापि क्रमयोगपद्या विकल्पाः सहकारिणां सन्निधौ कृतशक्तित्वात् अनेकेषां तु का स्थिता।
यदि द्वौ उपस्थितौ सत्याम् एव कृतशक्कर्तुः कार्योत्पादन सामर्थ्यात् अनेकेषाम् उत्पत्स्यमाण पदार्थानां विषये तथा स्थितेः तुल्यदशात्वात् सहकारी सन्निधानात् कृतशक्तित्वं तेषाम् अथवा अनेकेषां सहकारिणां चक्रजीवरकुलालादीनां सन्निधौ समीपे समीपोपस्थितौ तदा स्थिते घटस्वरूपेण पदार्थस्य स्थे सत्त्वस्य विषये कृतशक्तित्वं मृत्पिण्डादीनाम् इति शेषः। तो येषां एतावता स्पष्टं जातम्। भावानां चित्रशक्तीनाम् अभेदो हेमभेदवत् वैलक्षण्यमपूर्वत्वं बाह्याभासक्रियोद्गमात्। भवतां अत्र न श्रूयते, ध्वनिः न आयाति। जी जी श्रूयते। अच्छा, अर्थक्रिया समर्थत्वे वस्तुता शुक्तिकादेः तत्र स्थिता अवस्तुता चेत् नोक्तत्वादेषु नो उक्तत्वादेषु वस्तुता हेमवत् यथा कटककुण्डलादयो हेमो भिन्नाः किन्तु तेषु होम अभिन्नम् एव तथैव चित्रशक्तीनां विविधरूपाकृतिकृत्यवतां भावानां पदार्थानां घटमणिकमल्लकादीनां परस्परं भेदेऽपि मृदात्मना भेदः ननु तेषु वैलक्षण्यं मालिकादीनां मल्लकादीनां कथं च व्यवह्रियते। मल्लिकादीनां मल्लिका भविष्यति। नूतनत्वं च कथं व्यवह्रियते इति तत्राह बाह्याभास क्रियोद्गमात् बाह्ये लोके आभासाः प्रतीतिः यासां क्रियाणाम् अर्थक्रियाणां तासाम् उद्गमात्। बाह्याभास क्रियोद्गमात् वैलक्षण्ये अपूर्वत्वे वैलक्षण्यस्य अपूर्वत्वे हेतुमाह बाह्य आभास क्रियोद्गमात् इति व्यवहार। अर्थक्रिया समर्थत्वे प्रयोजन सिद्धि सामर्थ्ये सति एव भवति। ननु तत्र शुक्तिकादौ अवस्तुता अयथार्थता यथा चोक्तं धर्मकीर्तिना वक्तृव्यापार विषये योऽर्थौ बुद्धौ प्रकाशते प्रामाण्यं तत्र शब्दस्य नार्थतत्त्वनिबन्धनम्। यत्र अनेन येषां कश्चित् अपोहवादः भवति, येषां बौद्धानां अपोहवादः भवति, तत्र धर्मकीर्तिना प्रमाणवार्तिके लिखितं वक्तृव्यापार विषयो योऽर्थौ बुद्धौ प्रकाशते प्रमाणं तत्र शब्दस्य शब्द एव वक्तृणा यम् अर्थम् अभिधातुं यः शब्दः प्रयुज्यते स एव तस्य अर्थः। अर्थतत्त्वनिबन्धनं तत्र नास्ति, न उक्तत्वात्। इति चेत् न उक्तत्वात् अर्थक्रिया समर्थत्वात् एव एषु शुक्तिकादिषु वस्तुता। येषु अर्थक्रियासां ये शुक्तिका इति स्थाने रजतं कश्चित् शुक्तिकाया अर्थः रजतं स्यात्, रजतस्य अर्थः शुक्तिका इति वा कश्चित् अर्थं कुर्यात् तु तेन तद् कार्यं न सिद्ध्यति। इदानीं पुनः अर्थक्रियासामर्थ्यत्वाद् एव येषु शुक्तिकादिषु वस्तुता भवति। शुक्तिकादौ अयथार्थता शुक्तिकादौ अवस्तुता तर्ह्येव भवति यतो हि शब्दस्य अर्थेन सम्बन्धः अर्थतत्त्वनिबन्धनं न भवति इति स्यात् चेत् तो अत्र अस्य समाधानं क्रियते। यतो हि अत्र वस्तुता इति लिखितं, तत्र स्थिता अवस्तुता चेत् नोक्तत्वादेषु वस्तुता
पुरा वस्तुतः शुक्तिकादिके वस्तुतः वर्तते इमे निरधिष्ठान ब्रह्मवादिनः भवन्ति। येषां मते श्रूयते भगवान्, जी येषां मते जी शुक्तिका स्यात् अथवा न वा हाँ, स्यात् रिपीट। रजतस्तु प्रतीयते एव। जी रजतः जी रजतभ्रान्तिः भवति एव, शुक्तिका स्यात् न वा स्यात्। अतएव इमे शुक्तिकादौ अवस्तुता इति आक्षिपन्ति। तत्र मूले वस्तुता लिखितम्। अर्थक्रिया जी समर्थत्वे शुक्तिकादे वस्तुता अस्ति एव तावत्। घटो नश्यति आत्मन्येति किञ्चित् कुर्वन् किम् आत्मना नश्यति आत्मन्यकुर्वन् वा तदेवं स्थित एव सः। इदानीं पुनः क्षणिकत्वनिरासाय उपक्रमते विस्तरेण घट इति। ननु यदि घटो द्वितीयक्षणे आत्मना स्वयमेव नश्यति तर्हि इदं ब्रवीतु भवान् यत् क्रियात्मना केन रूपेण नश्यति। तो इति क्षणिकत्ववादिनः घटं सम्पूर्णं घटं घटस्येव क्षणिकत्वं यद्वा नाशम् इच्छन्ति, यद्वा घट संघातं येन घटं येन यः घटाद्याकारेण प्रतीयते तस्य परमाणोः एकैकस्य वा क्षणिकत्वम् इच्छन्ति। अस्मिन् विषये भवता किमपि अधीतं स्यात्। एवं ना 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 से कुर्वन् वा किं तदा कुर्वन् न भावं तद्घटादिकात् अन्यन्यं व्यतिरिक्तं वा यर्यनन्यस्तथाविधः। यदि अकुर्वन् नश्यति तदा सः घटः स्थित एव। न नश्यति इति तत्र क्रियाया अभावात्। अत्र नाशः इमे घट मुद्गरनिपातेन घटचूर्णनादि सदृशं नाशम् इच्छन्ति के खलु भवताः। अथ किञ्चित् कुर्वन् नश्यति इति उच्यते भवता। तर्हि किं कुर्वन् नश्यति? न भावं तेन भावपदार्थस्य उत्पादनं कुर्वन्। ननु कथम् एतत्? तत्राह तदिति यदि भावोत्पत्ति कुर्वन् नश्यति तर्हि सोत्पत्तिर्घटादेर अनन्या भविष्यति व्यतिरिक्ता वा। अनन्यम् अनन्यं किम् अन्वितम् इति अर्थे प्रयुक्तम्। अभिन्ने अपि नहीं अभेद अभिन्नमित्येव। अभिन्नम् अन्वय एव भेदः। घटात् भिन्नवस्तु उत्पत्तौ वाह उत्पत्तिसमये उत्पत्तिस्थले घटस्य घटव्यक्तौ तदतिरिक्तं किमायातं न किमपि नवत्वं दृश्यते अनुभूयते वा लोकैः। यथोत्पत्तो तथात्मना परतो वा कारणेन सर्वविभक्ति कुतस्तसिः कुतः विभक्ति। अच्छा, तसी ये तो सूत्रम अस्ति। सार्वविभक्तिकु विभक्तिकु तसी घटस्य विनाशे गृहीते अत्र विनाशपक्षे विकल्पाः समुत्तिष्ठन्ति इति शेषः। अथवा यदि असौ घटः नश्येत नश्यति एतावदेव यदि सत्यं तत्रापि सः घटः किञ्चित् कुर्वन् नश्यति अकुर्वन् वा इति तथाविधाः पूर्वोक्तसदृशाः विकल्पाः पुनरायान्ति। कथं? यदि घटः स्वयमेव नश्यति इति पक्षे बहवः विप्रतिपत्तयः बहवः विकल्पतयः आयान्ति। ते मते अभावक्रियां ध्वंसकार्यं प्रति घट एव घटव्यक्तौ एव कारणत्वे करणत्वस्वीकारे विकल्पाः पुनरायान्ति। न चाभावक्रियां घट एव करणत्वे सामग्री जनिकेति ते दर्शनं यद्भावस्य तुच्छस्य करणं कथम्। बहुभिस्तरिः तुच्छत्वं घटोऽपि जनयेत् कथं नाशं घटस्य जनयेत् तत्सम्बन्धितया स्थितम्। घटाद् भिन्ना सामग्री जनिका इति न स्वीक्रियते। करणात् स्वीकारे सामग्री घटाद् भिन्ना न स्वीक्रियते। तदुक्तं नन्दिना परनिरपेक्षाश्च भावाः स्वनाश इति। क्षणिकाः सर्वसंस्काराः इत्यकम्पः सौगतः सिंहनादः। क्षणिकाः सर्वसंस्कारा इत्यकम्पः सौगतः सिंहनादः।
अलोक प्रत्यक्षम व्यावहारिकं च एतत् इति बहुभिस्तैः तुच्छं हि घटोपि जनयेत् कथं दर्शनं यदि अभावस्य तुच्छस्य करणं कथं शब्द ज्ञानानुपातिनो वस्तुशून्यस्य अभावदर्शनं प्रत्यक्षत्वं स्वीक्रियते भवता न्यायवैशेषिकवत् तर्हि वक्तव्यं यत् तुच्छस्य असतः अभावस्य करणम् उत्पत्तिः कथं क्रियते ननु बहुविरेवं प्रतीतिः क्रियते यद् घटाभाव उत्पद्यत इति ये अद्य ये अस्मिन् पुस्तकं न आयाति किं PDF न आयाति दृश्यते न दृश्यते वशीचरणात् रामसलाई जी दिख रहा है अच्छा अन्य हाँ रामसलाई जी सर्वेभ्यः बहुत PDF धीमा धीमा से बहुत सूक्ष्म अत्यंत मलिन दिख रहा, मलिन मलिन दिख रहा अच्छा बहुत यदि प्रयास के बाद तुच्छस्य हाँ तो शब्दज्ञानानुपातिनो वस्तुशून्यस्य शब्दाः श्रूयन्ते प्रत्यक्षत्वं स्वीक्रियते भवता न्यायवैशेषिकवत् तर्हि इदं वक्तव्यं यत् तुच्छस्य असतः भावस्य करणम् उत्पत्तिः कथं क्रियते ननु बहुभिरेव एवं प्रतीतिः क्रियते यत् घटाभाव उत्पन्न इति तथापि घटः सद्वस्तु कर्तृतुच्छं शून्यम् अभाव सद्वस्तु कर्म कथं जनयेत न कथमपि इत्यर्थः न च तत्सम्बन्धितया घटसम्बन्धितया स्थितं वर्तमानं घटं नाशं जनयेत् इति वाच्यम् उत्पत्तिवत् विनाशेऽपि निमित्तान्तरापेक्षत्वात् विनाशेऽपि निमित्तवत् निमित्तान्तरापेक्षात् स्पष्टम् शून्यम् अभावम् असद्वस्तु कर्म कथं जनयेत् न कथमपि इति शून्यम् अभावस्तु किं वा नाश्यं न मृत्पिण्डं घटस्य जनकं भवेत् तदनाशे न किञ्चित् स्यात् घट एव न जायते किं वा मृत्पिण्डस्य समवायिकारणस्य घटोत्पत्तौ सति तज्जननात्मकस्य जननात्मके रूपे कार्ये यत्र तत्र क्वचित् योगीकृतसृष्टिं विहाय अत्र अनेन योगीकृतसृष्टि योगव्याघ्रादिनिर्माणं यद्वा योगिना यथा प्रथमे आहनिके यत् प्रोक्तं यत्र संयोगकृतसृष्टिः योगिना वा संकल्पेन यत् सृष्टिः क्रियते तस्य वा अत्र विवेक्षया एवं योगीकृतसृष्टिम् इति उक्तम् योगीकृत सृष्टिं विहाय इति उच्यते अच्छा योगी च योग शक्त्या काय विहादिकं काय व्यूहादि अच्छा योगीकृत सृष्टि विहाय योगीकृत सृष्टि व्यतिरिक्तम इति अस्मिन् बहुभ्यः मुद्रण त्रुटयः सन्ति किं वा नाश्यं न मृत्पिण्डं घटस्य जनकम् इति यावत् किं विधाय घटं नो वा मृत्पिण्डो विधीयताम् अकृत्वा करणं कुम्भे कृत्वा तस्य स्वरूपिणः विनाशेन सृष्टिर्भवति अविनाशे सृष्टिर्न भविष्यति येभ्यः अत्र तर्कः दीयते अग्रिमक्षणस्य उत्पत्तौ तर्कः दीयते यदि मृतपिण्डे किं विधाय घटं नो वा मृतपिण्डो विधीयताम् अकृत्वा करणं कुम्भे कृत्वा तस्य स्वरूपिता कुतो घटस्य जननाकरणानां जननाकारनामावधारणम् यावता प्राग्दशा नष्टा न प्रवृत्तिस्तथान्यथा विरोधे दण्डयोर्दृष्टान्तो अस्ति न ते क्वचित् तेजसा यहापि येभ्यः नाश इति पदेन
किं जी गृह्यते इत्यपि क्षुदक्षमः विचारः रहति। एभ्यः नाशं कृत्वा नाशं प्राप्तवांश्चेत् मृत्पिण्डः वेदे नाश इति अदर्शनम् एव तावत् नाशः यद्वा विनाशः प्रणाशः ये प्रत्ययादिपूर्वकं यद् भवति नशदर्शने इति धातोः जी ततिमे यत् आर्षाः वैयाकरण यस्मिन् अर्थे अस्य यादृशम् अर्थम् इच्छन्ति तादृशम् एभ्यः न स्वीक्रियते। यदि मृत्पिण्डः न करोति न नश्यति इत्यर्थः तदा कुम्भे घटस्य विषये अकरणं किमपि न कृतं तेन मृत्पिण्डेन कृत्वा नाशं प्राप्तवान् चेत् पिण्डः तदा तस्य मृत्पिण्डस्य स्वरूपिता पिण्डस्वरूपता कुतः कथमपि नावशिष्येत इत्यर्थः हेतुमाह घटस्य इति तदा स मृत्पिण्डः घटस्य जननाकारः नामावधारणं तदुत्पत्ति तदाकार तन्नाम्नां च निश्चयं करोति। अवधारणो हेतुमाह यावता इति यस्मात् कारणात् मृत्पिण्डस्य प्राग्दशा मृत्पिण्डदशा नष्टा घटाकृत्यादयः लब्धाः तस्मात् अतन्यथा यदि प्राग्दशानाशो न स्यात् तदा किं भवेत्। ये अत्र कः वर्तते मिश्राजी देवेंद्र जी। नहीं देवेंद्र जी नहीं, अन्य के सन्ति में मोहित जी। अच्छा मोहित। मोहित महाभागा ये जठरपाक मोहितः पीलुपाक न्यायः ज्ञायते भवता? पीलुपाक न्यायः किं भवति? आगतः अच्छा देवेन्द्र आगतः पुनः अपगतः न गता इदानीं अच्छा एकवारम् नास्ति। पीलुपाक कदाचित् आगतः इदानीं नास्ति। अच्छा पीलुपाक जठरपाक न्यायः किं भवति? एतत् पीलुपाक जठरपाक न्यायः ज्ञायते। सतीश महोदय भवद्भिः ज्ञायते? नहीं अस्य किमपि यथा औषधं भवति तस्य किमस्ति यथा भ्राष्ट्रे येषां मते भ्राष्ट्रे यदानीम् आमघटः न्यस्यते मृत्पिण्डादिभ्यः चक्रकुलालदण्डादिसंयोगेन घटं मृत्पिण्डेन घटं निर्मीयते आमः स एव घटः भ्राष्ट्रे पाकार्थं न्यस्यते। यः घटः तस्मात् निर्गच्छति स एव घटः यद्वा अन्यः परिणतः घट प्राक्तनस्य परिणामः वा। भवतु नाम अवधारणे हाँ तो यदि प्राग्दशा नाशो न स्यात् तदा किं भवेत्? मृत्पिण्डस्य प्राग्दशा मृत्पिण्डदशा नष्टा घटाकृत्यादयश्च लब्धाः तस्मात् अत अन्यथा यदि प्राग्दशा नाशो न स्यात् तदा किं भवेत् इति प्रश्ने उत्तरम् आह न प्रवृत्तिः समृतपिण्ड एव स्यात् फलतो घटभावे जलाद्याहरणे प्रवृत्तिरेव न स्यात्। अत्र आमघटादौ यस्य अतिव्याप्तिः वर्तते। दण्डघटयोर्विरोधे विनाश्यत्वात् विरोधः तत्र ते मते क्वचिदपि दृष्टान्तो नास्ति। तत्र हेतुमाह तेजसा विरोधे दण्डघटयोर्दृष्टान्तोऽस्ति न ते क्वचित् तेजसा तमसो यस्मात् न विनाशस्त्वयेष्यते अकार्यत्वाद् विनाशस्य प्रतिबन्धो न चापि ते स्थिरस्य प्रतिबन्धत्वात् क्षणिकस्य न युज्यते। कपालादि जन्यत्वम् अभावस्तस्य संगता सत्यस्य कारणापेक्षा घटादि जननी नश्वरा नश्वरत्वेपि स्वभावे प्रविकल्पना अत्र नैव प्रवर्तन्ते हेतुसन्निधि नश्वराः। यदि दंड घटयोः पारस्परिक विरोध विषये क्वचित् दृष्टान्तः नास्ति। अत्र दण्डः हि नाम येन किं चक्रं परिवर्त्यते स दण्डः नाभिप्रेतम् अभिप्रेतं वा?
विरोधे दण्डघटयोर्दृष्टान्तोऽस्ति न ते क्वचित् तेजसा तमसो यस्मान् न विनाशस्त्वयिष्यति। अत्र येन दण्डेन मुदगर इत्यविधेन घटः चूर्णीक्रियते, घटचूर्णनं भवति, स दण्डः अभिप्रेतः। कथम्? अन्यथा शैली अत्यन्तं हाँ जी, शैली सरसा नास्ति। शैली अतीव किं नाम एभ्यः प्रसिद्ध उदाहरणे अतीव पटवः भवन्ति काश्मीरका बौद्धाश्च। बौद्धानामपि दृष्टान्तेषु बहु वैचित्र्यं भवति। मोहितजी आगतः श्रीचरणेषु प्रणामः स्वामिपाद। नारायण भगवान्। ये पीलुपाकन्यायः जठरपाकन्यायः किं भवति जानाति? पीलुपाकः जानाति? पीलुपाक जठरपाकः ये वैशेषिक नैयायिक वैशेषिकयोर्मध्ये कश्चित् शास्त्रार्थः वर्तते। क्वचित् अन्विष्यतां शब्दकल्पद्रुमे। जी जी। तो अयम् अभिप्रायः बौद्धमते तेजसो अन्धकारयोः न परस्परविनाशविनाश्य भावः। मन्दप्रकाशसत्तायामपि तमसाधिक्यात् सत्तस्य। इति ये केचन श्रूयते किं नाम ध्येयः सतीसा महाभागा। केचन तमः प्रकाशवत् विरुद्धस्वभावयोरितरेतरभावानुपपत्तिः सिद्धायाम् इत्यस्मिन् एनां विप्रतिपत्तिं केचन जनाः उपस्थापयन्ति। बौद्धमते तेजो अंधकारयोर् न परस्परं विनाशक विनाश्य भावः। तेषां यथा अस्माकं भगवता भाष्यकारेण लिखितं तमः प्रकाशवत् विरुद्ध स्वभावयोः, तो येषां स्वभावः विरुद्धम्, अन्यत्र नाश्यनाशकत्वं नास्ति। कथं नास्ति? तत्र हेतु वर्तते मन्दप्रकाशसत्तायामपि तमसाधिक्यस्य सत्त्वात्। सत्यमेतत्। अतवेच प्रकृष्टप्रकाशोपस्थितौ अपसृतो भवति, तस्मात् न तेजसतमसोर्विरोधः। यदि कश्चित् बौद्धः प्रत्यवतिष्ठेत ब्रूयात् च भवन्मते तमः प्रकाशवत् विरुद्धस्वभावयोरितरेतरभावानुपपत्तिः यदि यत् मन्यते, तत्र अस्माकं मते तु ईदृशी व्यवस्था क्रियते। तत्र भवता किं वक्तव्यम् अस्मिन् प्रसङ्गे? इष्टापत्तिः चरणः केवलं तत्र पूर्वपक्षिणाम् अनुवादः कृतः आसीत्। सः भागः पूर्वपक्षानुवादः। यदि पूर्वपक्षे एते अन्यो दोषः दीयते तत् अस्माकम् इष्टमेव तत्। अच्छा, तमसाधिक्यम् अत एव च प्रकृष्टप्रकाशे उपस्थितः, तस्मात् अस्ति विरोधः। नहीं, किन्तु अत्र अनेन तस्मात् न तेजस्तमसोर्विरोधः। विरोधस्तु समायात्। अपरं च भवन्मते विनाशस्य अकार्यत्वात् प्रतिबन्धोऽस्ति, प्रतिबन्धः अवरोधो व्याप्तिर्वा। प्रतिबन्धः अवरोधः भवति व्याप्तिर्वा। यतो हि स्थिरस्य द्वितीयक्षणध्वंसिनः पदार्थस्य एव प्रतिबन्धत्वं प्रतिबन्धत्वं न युज्यते। कपालादिकजन्यत्वं, कपालादिकस्य जन्यत्वं मृतपिण्डस्याभावः, अथवा कपालादिकेन घटस्य जन्यत्वं कपालस्याभावः। तस्य तादृशस्य सत्यस्य स्थायी पदार्थस्य कपालादेः कारणापेक्षा चक्रचीवराद्यपेक्षा संगता। द्वेद महाभागा पुच्छभाण्ड चीवराण्यंग एकः सूत्रं वर्तते। अस्ति स्वामिपादः। तो तत्र चीवर इति पदस्य भिक्षुभिः विधृतं वस्त्रविशेषः भवति। किमपि शिरणं वस्त्रं, कथञ्चित् शिरणं वस्त्रं चीवरपदेन उच्यते। अत्र
हाँ अच्छा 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 जीवस हाँ। चीवर इति कस्मिंश्चित् भिन्ने अर्थे गृह्यते बौद्धैः। नहीं, चीवरम वस्त्रमेव स्वामिपदा यथा चक्र चीवरं न्यायेन कुलाले हाँ अपि हाँ हाँ। तस्य प्रयोगः भवति तथा चीवरे किमपि मलिनं वस्त्रं तथा स्वच्छं न भवति सामान्यं वस्त्रं। तस्यैव चीवर हाँ चक्रचीवराद्यपेक्षता। हाँ हाँ तदेव तदेव। अच्छा अच्छा घटनिर्माणे अपि चीवरापेक्षा भवति किम्? हाँ किमपि कर्तते तेन यथा किमपि चक्रद्वारा। चीवराण्यङ् हाँ हाँ तत्र चीवर इति मलिनं वस्त्रं भवति। हाँ हाँ निमित्तकारणानाम् आवश्यकता तथा सर्वत्र इति शेषः। नश्वरा नश्वरत्वेपि स्वभावे प्रविकल्पना अत्र नैव प्रवर्तन्ते हेतुसन्निधि नश्वराः स्वभावत्वात् स्थितं स्थितं तस्माद् एकं तत्त्वं तथा स्थितेः भेदेन वाप्यभेदेन यदि वा नैकरूपता स्वभाववादं मनसि आधाय कथयति नश्वरा नश्वरत्वेपि इति नश्वरा अनश्वरत्वेपि पदार्था नश्वरा क्षणिका वा स्युः अनश्वरा अक्षणिका वा। चार्वाकाः बौद्धानां पूर्वपक्षिणः सन्ति। बौद्धा वा चार्वाकाणां पूर्वपक्षिणः? तत्र उभयोः परस्परवार्ता आसीदिति न ज्ञायते। यदि चार्वाका अपि चत्वारि एव पदार्थान् स्वीकुर्वन्ति चार्वाकाः। अधुना स्वभाववादं मनसि स्वभाववादिनः चार्वाकैकदेशिनः भवन्ति। कथं भगवन्? स्वभाववादः चार्वाकैकदेशिनः सन्ति। नश्वरा नश्वर इति किण्वादिभ्यः मदिरादिवत् जगदुत्पत्तिं मन्यते। यदा किण्वादिभ्यः मदिरा येषां मादकत्वगुणानाम् आधानं भवति अतः स्वभावमेतत् पदार्थानां स्वभावे एव तत्तत् जगदाकारेण परिणमति। अस्य कृते कश्चित् जगत्कर्ता ईश्वरः नास्तिकाः एव चार्वाकाः। न कल्पितव्यः। तत्र हेतुम् आह स्वभावत्वात् तेषां वस्तूनां ये स्वभावाः ते ये तथैव स्थास्यन्ति न तत्र परिवर्तनविनाशादीनां संकालेषु स च स्वभावः सर्वत्रैकः सच्चिदानन्दक्रियारूपः तस्मात् एकं तत्त्वं स्थितं तत्र कटककुण्डलादिवत् भेदेन अथवा सुवर्णत्वादिना भेदेन वा विचारयतु भवान् यथा स्थितेः दशायाः सर्वत्र तथात्वात्। ननु सामान्याभावतः प्रतिबन्धस्य व्याप्तिर्वा भावात् एकरूपता सर्वत्र एकतत्त्वस्य सत्ता नास्ति इति चेत न भवन्मतस्य अनुमानप्रमाणस्य उच्छेदापातात् तदा भवतो नानुमानता इति न च सा अनुमानता अपोहेन तदभिन्नत्वरूपेण व्यावृत्ता भविष्यति इति वाच्यं तस्यैवानुपपन्नत्वात् तदा सोपि अपोहोपि केन साधनेन उपपद्यते सिद्ध्यति न केनापि इत्यर्थः। स्वोक्तम् उदाहरणेन दृढयति घटमानयति। घटमानय शब्दस्य प्रतिषेधेन वाच्यता घटादेरपोहेन किं घटं प्रतिपद्यसे। शून्यतां वा शून्यतायां व्यर्थता शब्दगोचरे युगपद्वा घटात्यर्था जगत्यानन्त्यमागताः। घटमानय सामान्याभावस्तरिः भवतो नानुमानता सा भविष्यत्यपोहेन सोऽपि केन उपपद्यते। यत् अपोहा येषाम् अपोहा भवति घटादीनां ये शराब कलश इत्यादीनां व्यावर्तनेन जाति इति निरासेन ये अपोहवाद विषये किमपि भवता अधीतं न वा? नहीं ये शब्द प्रमा इत्यस्य एका प्रक्रिया भवति। शाब्दिक प्रमा।
जी शाब्द प्रमा इति प्रक्रियायाम् अनेन ये भास्कर महाभाग प्रभाकर भट्ट महाभाग कोऽन्यो सन्ति भवतां परिचिताः सन्ति किम्? सर्वदर्शने एवं प्रभाकर तेषां प्रबन्धः वर्तते दीर्घप्रबन्धः अच्छा तत्रेभ्यः येषां मतम् उपस्थाप्य मतम् उपन्यस्तम् अधि अपोहवादः वन्यापोहवादः अपोहवादनिरासः तो अनेन केनो सोऽपि केन उपपद्यते सामान्यभावः यदि घटमानः शब्दस्य प्रतिषेधेन वाच्यता अघटादेरपोहेन किं घटं प्रतिपद्यसे एवमेव येषां मतम् अघटादीनां घटव्यतिरिक्तानां पदानाम् अपोहेन घटः घटं प्रतिपद्यते तो किं घटं प्रतिपद्यते अर्थात न प्रतिपद्यते निषेधमुखेन भवति न भवति इति शेषः घटः केनचित् उक्ते किम् अघटादे घटाभिन्नानां यावत् पदार्थानाम् अपोहेन व्यावृत्या निषेधेन वा घटं भावात्मिकां कम्बुग्रीवादिमतीं व्यक्तिं प्रतिपद्यसे जानासि शून्यतां वा शून्यतायां व्यर्थता ज्ञानगोच शब्दगोचरे युगपद्वा घटात्यर्थः जगत्यानन्त्यमागतः। ये तो घट शब्दोच्चारणे बहु शोभनं तर्कं वर्तते सोमानन्दपादेन ये अघटादिपदानां घटव्यतिरिक्तानां पदानां तु ये तु असङ्ख्याकाः भवन्ति कथं शून्यतायां यदि शून्यतायाः प्रतिपत्तिर्भवति तदा शब्दगोचरे घटशब्दोच्चारणविषये व्यर्थता घटः इति शब्दोच्चारणम् एव व्यर्थः स्यात् इति भावः अथ युगपदेव एक सहैव घटाद्यर्थः घटज्ञानं शून्यज्ञानम् अपोहज्ञानं च जायेरन् इति तदा घटाद्यर्थः जगति आनन्त्यम् असङ्ख्याता आगताः सम्प्राप्ता घटार्थस्तु एक एव भवति घटात् घटव्यतिरिक्तार्थाः संख्याताः भविष्यन्ति तेषां निषेधः यद्वा तेषां घटकर्मक पूर्व देश वियोगानुकूलोत्तरदेश संयोगजनक व्यापार वास्त्वं भव इत्येवं रूपः किं प्रतिषेधेन निषेधमुखेन न भवति इति अतएव एभ्यः अपोहवादः एतावता खण्डितम्। निवृत्ते वाच्यसंबंधे प्रद्वेषो विधिगाः परम् अघटत्वं न सामान्यं किं न वा ह्यविशेषकम् तस्याप्यवस्तुरूपत्वे न किञ्चित् कथितं भवेत् एतावान् वाच्यसंबंधो यः अन्तः स्फुरणात्मता घटपद घटस्य अर्थः इत्यनयोर्मध्ये वाच्यवाचकसम्बन्धः नास्ति इति बौद्धमतम्। ज्ञातम् अवगतम्? घटमानय इत्यादि विधिवाक्येषु तत्र बहु पौर्वापर्यविरोधः स्यात्। विधिवाक्यम् आकर्ण्य प्रवृत्तिनिवृत्तिः किमपि न भविष्यति येषां मते। यदि भवन्मते घटनाम पदं घटस्य अर्थः ऋतुवज्ञाकारः कम्बुग्रीवादिमत् आकृतिविशेषः इत्यनयोर्सम्बन्धः एव नास्ति तर्हि प्रयोज्यवृद्धेन प्रयोज्यवृद्धाय घटमानय इति उक्ते सति आदिष्टे सति तत्र न तु प्रवृत्तिर्भविष्यति न तु निवृत्तिर्भविष्यति। अघटत्वं सामान्यं भविष्यति घटत्वं समस्तघटव्यक्तौ वर्तते अघटत्वं घटव्यक्तिं विहाय ब्रह्माण्डे न तु सामान्यं भविष्यति अविशेषः अपि न भविष्यति अतएव अपोहस्य वस्तुरूपत्वात् अपोह नाम अपोहवादः निरस्तप्रायः। भगवान् तद् अपोहस्य लक्षणं वर्तते
तद् भिन्नत्वं यथा घटात् भिन्नः संसारः संसारात् भिन्नः घटः। घटः। हाँ, एवं प्रकारेण भिन्न भिन्न निषेध प्रकारेण घटस्य प्रतिपादनं क्रियते, न तु वाच्य भाव संबंधेन इति वाच्यवाचक शोभनम्। हाँ, इति बौद्धः तत्तद् भिन्न भिन्नत्वमेव बोधत्वम् इति सिद्धान्तः इति च। एवं बौद्धानां परन्तु मतम्। बौद्धानां परन्तु घट इत्युच्चारणे कस्याचित् व्यक्तेः बोधः भवति, न तु भिन्न निषेधस्य बोधः भवति। निषेधस्य बोधः न भवति, अघटस्य बोधः न भवति। न भवति, उच्चारिते सति अघटस्य बोधः न भवति। न भवति। अतएव अपवादः खण्डितः। अयं विषयः मञ्जूषायां प्रतिपादितः अस्माभिः। अच्छा, अत्र एवं वक्तव्यम् अस्ति यत् किमपि सावशेषः वर्तते प्रसङ्गः। द्विधा सन्ति। प्राचीनबौद्धेषु अपोहवादः वर्तते, नव्यबौद्धेषु अन्यापोहवादः वर्तते। अच्छा। अन्यापोहे यत् अनेन प्रोक्तं यत् तत्र तु जगत्यानन्त्यम् आगताः, युगपद्वा घटाद्यर्थः जगत्यानन्त्यम् आगताः। तो अत्र अन्यापोहवादः घटव्यतिरिक्तस्य अन्यस्य अपोह, अन्येषां वा अपोह। घटव्यतिरिक्तानाम् अपोह नाम अन्येषां निषेधे कृते सति घटे एव आगच्छेत्। तत्तु अत्र गोबलिवर्धन्यायः अत्र सुसङ्गतं वर्तते। वाह गोवहनादीनि व्यावृत्य गव्येवावतिष्ठते। यथा यदि गोबलिवर्धन्यायः बलिवर्धा अपि गौ, कथं बलिवर्धः अपि गौ, वैशिष्ट्यम् एका दुह्यते, गौ दुह्यते, अपरः वाहादिषु नियुज्यते गोबलिवर्धन्यायेन। तद्वत् यदि गौ अपेक्षते, गौ इति गो वा बलिवर्धः वा इति भेदे इति गौ इति उक्ते सति बलिवर्धस्य अपोहः भवति इति निरासः भवति, व्यावर्तनं भवति, तर्हि गौ एव अवतिष्ठते। एवं अघटस्य निरासे घटव्यतिरिक्तानाम् अपोहे सति घट एव तस्य अर्थः भवति। एवं नूतनानां बौद्धानां मतम् एतत्। येषां न किञ्चित् तथाप्यवस्तुरूपत्वे न किञ्चित् कथितं भवेत् एतावान् वाच्यसम्बन्धो यदन्तः स्फुरणात्मता। प्रत्यक्षानुमानादीनां प्रमाणानां विषया ज्ञेया सेवान्तःस्फुरणात्मता। वैयाकरणानां मते तु लौकिकानां पदानामपि वाच्यवाचकसम्बन्धः नियतं नास्ति। अस्ति वा? अस्ति, व्यवहारात् नैतः सम्पदः। व्यवहारे असौ कथयति अन्तःकरणे यत् स्फुरति नेताः अस्ति, व्यवहारे नियताः सन्ति। नेताः सन्ति। उदयनाथ ईश्वरादि समयेन ज्ञातः, इदानीं ऋषिपरम्परया स्मर्यमाणः वर्तते। ऋषिपरम्परया तु वैदिकानां पदानाम् अर्थः अर्थेन वा सर्वेषां शब्दानां लौकिकानां संकेतः। लौकिकानां यथा पितृवनम् इति उक्ते सति पितृवनम् इत्युक्ते सति परेतभूमिः इत्यस्य ग्रहणं भवति। पितृवनं कश्चित् वनविशेषः न भवति। तत्तु सांकेतिकः शब्दः, समासशक्तिबलात् रूढि इत्यनेन पितृवनं श्मशानेष्वेव रूढि। तो प्रत्यक्षतः तो पितृवनम् और श्मशान इत्यनयोः कश्चित् सम्बन्धः स्पष्टः सम्बन्धः नास्ति। एवं भूतेषु समासशक्ति स्वीकृते समासबलात् काचित् अपूर्वा शक्तिः तत्र कल्पते। पितॄणां वनम् उत्तरपदपदार्थः नहीं तत्व पदार्थः पूर्वपदार्थः जः स्वार्थः व्यक्ति, अतः प्राक्तन पदार्थः त्यज्यन्ते, नवीनाः एव शक्तयः कल्पन्ते। प्रत्यक्षानुमानादीनां प्रमाणानां विषया ज्ञेया सैवान्तःस्फुरणात्मता। एतावान् वाच्यसम्बन्धो यदन्तः स्फुरणात्मता। यस्मै यत् स्फुरति सहैव तत्पदस्य अर्थः तदेव उदाहरणेन पुष्णाति।
यस्य सिद्ध सोमानंद पादस्य ये तर्कः वर्तते। अंतःकरणे यस्वर्णा भवति स एव शब्दस्य अर्थः। शैवान्तःकरण शैवान्तःस्फुरणात्मता अंतःस्फुरण अंतःकरणस्फुरात्मा हिंद्याम् अनुदितम्। हिंद्यां मूले तु वर्तते एतावान् वाच्यसम्बन्धो तस्याप्यवस्तुरूपत्वे तस्यापि तस्या नाम वाच्यसम्बन्धस्य तस्यापि अवस्तुरूपत्वे न किंचित् कथितं भवेत् एतावान् वाच्यसम्बन्धो यदन्तः स्फुरणात्मता। ये अपोहवादः अपि इत्येव वर्तते। अपोहस्यापि अवस्तुरूपत्वे न किंचित् कथितं भवेत् न किमपि युक्तम् इत्यर्थः। तस्मात् घटादिपदानाम् एतावान् एव वाच्यैः अर्थैः सह सम्बन्धः ये बौद्धानां मतमस्ति। अंतःस्फुरणात्मकं श्रूयते सतीशा जी? सतीशा महाभागा? ये बौद्धानां एतावता बौद्धानां मतमासीत्। तस्यापि अवस्तुरूपत्वे न किंचित् कथितं भवेत् एतावान् वाच्यसम्बन्धो यदन्तः स्फुरणात्मता। अंतःस्फुरणात्मता एव वाच्यसम्बन्धः। यन्तःस्फुरणात्मता याम् अंतःस्फुरणात्मता उपलब्धिः पुनर्ज्ञेया प्रमाणान्तरगोचरा धूमात् सम्बन्धतो वन्येः परोक्षे स्फुरणं न किम् तदैव उदाहरणेन पुष्णाति। एतावता अपोहवादमतम् अनुद्य पूर्वपक्षमात्रम् एव एतावता मीमांसितम्। अपोहवादे यतो हि तयोर् कश्चित् विशेषः नास्ति, सम्बन्धः विशेषः नास्ति, तो तर्हि किं स्यात् यत् अंतःस्फुरणाम् एव शब्दस्य अर्थः केन पदेन केन को अर्थः गृह्यते, कम् अर्थम् उद्दिश्य केन कः शब्दः किमुच्यते इत्येव तस्य शब्दस्य अर्थः यतो हि नियतं नास्ति बौद्धानां मते। मया एवं लौकिकेषु अपि किं नियतं भवति वाच्यवाचकयोः सम्बन्धः यद्वा देशतः कालतः ये भिन्नं भवति खलु श्रीचरणं। वैदिकानाम् एव पदानाम् औत्पत्तिकः सम्बन्धः विपरीतं सर्वेषां वा? वैयाकरणानां किं मतं भवति श्रीचरण? हंसले महोदय आम् एव तु उक्तं वैयाकरणानां मध्येपि समासष्टिः इत्यादि शब्दाः तेषां वाचकत्वं तु अस्ति, परन्तु अपभ्रंशेषु शक्तिषु परन्तु पुण्यजनकता नास्ति। अतः तेषां प्रयोगे पुण्यप्राप्तिः वाचकता तु अस्त्येव अस्माकं सिद्धान्तः। परन्तु वैदिक प्रक्रियायां पुण्यप्राप्तिः अत्र पुण्यप्राप्तिः नास्ति, केवलं व्यवहारार्थं। परन्तु वाचकता समानरूपेण इति वर्तते इति कश्चित् अस्माकं सिद्धान्तः अस्ति। किंच यदिच्छा शब्दाः तत्र गौणी शक्ति सम्प्रदायः साक्षात् शक्ति गौणी शक्तिरपि यथा तस्य नाम कुबेरः इत्यादि कृत्वा तो आरोपिता शक्ति तत्र साक्षात् शक्ति नास्ति, आरोपिता शक्ति एवं कथन्ति तो गौणः व्यवहारः अस्माभिः उत्पाद्यते, परन्तु वाचकता अस्ति पुण्यजनकता नास्ति। पुण्यजन्यत्वं वरं इति आर्षाणां सिद्धान्तः। धर्मः नास्ति। बौद्धानां स्वगतानां मध्ये वाच्यवाचकयोः सम्बन्धः एव नास्ति। येषां प्रयोगे धर्मः न प्राप्यते। अंतःस्फुरणम् एव यस्य पदस्य वाच्यस्य यो अर्थः अंतःकरणे स्फुरति यं च अर्थम् उद्दिश्य वक्तृणा उच्यते स एव तस्य अर्थः, अन्यत् कश्चित् नियामकः नियतं किमपि नास्ति। किन्तु उदयनाचार्येण उक्तं ये कर्मत्रस्वामिनां वेदार्थभाष्ये लिखितं वेदार्थपारिजाते कि बौद्धैः अपि उदयनाचार्येण लिखितं यत् बौद्धाधिकारे
अग्निहोत्रं जुह्यात् इत्यस्य श्वमांसं भक्षयेत् इति अर्थः तर्हि एव न भवति, यतोहि वाच्यवाचकयोर् शब्दार्थयोः सम्बन्धः नियतम् अस्ति अपि बौद्धेषु। महाभाष्यकारः लिखति समानायाम् अर्थावगतौ शास्त्र धर्म नियमः क्रियते। समानायाम् अर्थावगतौ शास्त्रेण धर्म नियमः क्रियते। धर्म नियमार्थः एव शास्त्रमस्ति। धर्म नियमः अभक्ष्यं ग्रामः धर्म नियमः मया एकवारं बहुकालात् न अभ्यस्तं। धर्म नियमाधिकरणं मया अधीतं पूर्वं बहुकालपूर्वम्। अद्य पूजार्थं विलम्बः भविष्यति। अष्टमी अद्यैव मन्तव्या श्वस्तने वा? अच्छा, श्वः रात्रौ अष्टमी न भविष्यति? न भविष्यति। तो श्वः परश्वः, श्वः एनं समाप्य श्वः परश्वः तु रोचकं प्रसङ्गः। उपायत्रयम् और शक्तिपातादि विधौ स्वमतस्य सिद्धान्तस्य प्रतिपादनं श्वः भविष्यति। उपायत्रयम् उपायचतुष्टयं तो तस्यैव मुख्यम् उपादेयता अस्मिन् यदस्माभिः अभ्यस्यते। श्रीविद्याक्रमे क्रमान्तरे वा ये दीक्षिताः सन्ति तेषां कृते एतावता केवलं परमतनिरासः स्वमतस्थापनम् एव तर्कप्रधानम् आसीत्। अत्र बहु भक्तिभावः नास्ति। श्वतः किञ्चित् रोचकं भविष्यति। तो श्वः परश्वः पूर्णतां भविष्यति। जी नारायण। ओम स्फटिकरजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विविधविविधभूषं दक्षिणामूर्तिमीडे दक्षिणामूर्तये तुभ्यं वटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे। यस्मिन् सर्वं यतः सर्वं यः सर्वं सर्वतश्च यः यश्च सर्वमयः नित्यं तस्मै सर्वात्मने नमः। रोगनं विरमामः तावत्।